కార్యక్రమానికి అతిథిగా విచ్చేసిన జస్టిస్ శ్రీ జి చంద్రయ్య గారిని సహస్ర కలశాభిషేకంలో పాల్గొనవలసిందిగా కోరుతున్నాం. అలాగే ముఖ్య అతిథి జస్టిస్ శ్రీ ఎంఎస్కే జైస్వాల్ దంపతులను సహస్ర కలశాభిషేకంలో పాల్గొనవలసిందిగా కోరుతున్నాం. नमो नमः सभापतिभ्यश्च वो नमो नमो श्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः व्याधिरेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः दृगुम्हतेभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो निरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः तुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहेतृभ्यश्च वो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मालेभ्यश्च वो नमो नमः पुण्यश्चेभ्यो निजादेभ्यश्च वो नमो नमः निजगृभ्यो नमो मृगयेभ्यः श्वलेभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च गण्डाय च नमः कवर्तिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविभिष्टाय च नमो मेढुत्तमाय केशुमते च नमो ह्रस्वाय च वामनाय च नमो स्वपरिशीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्नियाय च प्रथमाय च नमः आजने च गिराय च नमः शीघ्रयाय च जीभ्याय च नमः ऊर्ण्याय च वस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो ह्यमाय च पगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोम्याय च श्रियाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्रोण्याय च वसाम्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्नते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुतसेनाय च नमो दुन्दभ्याय च हनन्याय च नमो धृष्टवे च प्रभुजाय च नमो दौदाय च प्रहिताय च नमो निषङ्गिणे च सुधिमते च नमस्तीक्ष्णे च विधिने च नमः स्वायुभाय च सुधन्वने च नमः स्मृत्याय च पक्षाय च नमः नीत्याय च नमः सूत्याय च धनस्याय च नमो नात्याय च वैशन्ताय च सूत्याय च वत्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च तप्याय च वाक्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च ॐ हर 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 नमः सोमाय च नमस्ताम्राय चारुणाय च नमः शृङ्गाय च पशुपतये च नमः नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमः रक्षेभ्यो हरिवेदेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः वार्याय च नमः चोत्तरणाय च नमः आचार्याय च लाज्याय च नमः शुष्याय च फेन्याय च नमः सिहत्याय च प्रवाह्याय च
नम हिरण्याय च प्रवक्ष्याय च नमः किगुंसिलाय च क्षयनाय च नमः कवर्तिने पुरस्तये च नमो गोष्ठ्याय च कृत्याय च नमः कल्याय च गीत्याय च नमः ज्याय च गक्परेष्ठाय च नमः हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च च नमः शुष्क्याय च हरित्याय च नमो लोक्याय च लभ्याय च नमः ऊर्जाय च सोत्याय च नमः परण्याय च परण्यशक्त्याय च नमः पगुरमाणाय च अधिष्ठते च परमाक्षितते च प्रक्षितते च नमः वह्निकेभ्यो देवानागुम्भ्यो नमः विक्षीणकेभ्यो नमः विजिन्मत्केभ्यो नमः आनिरहतेभ्यो नमः आमीभत्केभ्यः ग्रामे अन्धदस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माहेर्मारोमो येषां किञ्चनामवत् या ते रुद्रशिवानो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजे दयानो मृडजीवसे इमागुं रुद्राय तमसे कवर्तिने क्षयद्वीराय प्रभरामहे मतिम् यथा नश्यमसद्विपदे चतुष्पदे विश्वं दुष्टक्रामे विघ्ननादुरम् मृडानो रुद्रोदनो मयस्कृति क्षयद्वीराय नमसा निधेमते यच्छञ्जयाश्च मनरायये विदानदस्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्भकं मानमुक्षन्तमुदमानमुक्षितम् मानो मधेक्षितरं मोदमादरं प्रियामानस्तनवो रुद्रनीरिजः मानस्तोकेतनये मानहायुमानो गोजुमानो श्वेजुनीरिजः वीरान्मानो रुद्रभावितो वधेरविष्मन्तो नमसा विधेमते आरात्ते गोघ्नमुदपूरुशक्ते क्षयद्वीराय सुन्नमस्मेते स्तु रक्षाजनो अधिजदेव प्रोक्ष्यधाजनः शर्म यच्छद्विवरः स्तुहि श्रुतङ्गर्तसदयुवानं मृगन्तधेममुपहत्तमुग्रम् मृगाचरित्रे रुद्रस्तवानो अन्यन्मे अस्मन्निभवन्तु सेना परिणो रुद्रस्य हेतुर्वृणत्वपरित्वेजस्य दुर्मतिरघायोः अवस्थिरामघवध्यस्तनुष्वमेध्वस्तोकायतनजाय मृडया सावच मे स्तोमश्च मे गिरिश्च मे दीक्षा च मे तपश्च मरुतश्च मे व्रतञ्च मे होरात्रयोर्वृत्या बृहद्रभन्दने च मे गज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रियविश्च मे प्रियवीज मे यमाश्च मे पञ्चाविश्च मे पञ्चावीज मे त्रिवत्सश्च मे त्रिवत्सा च मे दुर्यवाच्च मे दुर्योही च मे मध्यवाच्च अष्टौही च मुक्षा च मे वशा च वृषभश्च मे मेहश्च मे नत्वाश्च मे धेनुश्च येन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां ज्ञानो कल्पतां चक्षुर्यज्ञेन कल्पता गुश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे विगुञ्जतिश्च मे त्रयोविगुञ्जतिश्च मे पञ्चविगुञ्जतिश्च मे सप्तविगुञ्जतिश्च मे नवविगुञ्जतिश्च मे षट्त्रिगुञ्जश्च मे त्रयस्त्रिगुञ्जश्च मे चतुस्रश्च मे ष्टौ च मे द्वादश च मे त्रयोदश मे ओम निधनपतये नमः। ओम निधनपतान्तिकाय नमः। ऊर्ध्वाय नमः। ओम ऊर्ध्वलिङ्गाय नमः। ओम हिरण्याय नमः। ओम हिरण्यलिङ्गाय नमः। ओम सुवर्णाय नमः। ओम सुवर्णलिङ्गाय नमः। ओम दिव्याय नमः। ओम दिव्यलिङ्गाय नमः। ओम भवाय नमः। ओम भवलिङ्गाय नमः। ओम शर्वाय नमः। ओम सर्वलिङ्गाय नमः। ओम शिवाय नमः। ओम ज्वलाय नमः। ओम आत्माय नमः। ओम परमाय नमः।
एतत्सोमस्य सूर्यस्य सर्वलिङ्गग्रस्थापयति मन्त्रं पवित्रम् ॐ सर्वाय देवाय नमः ॐ ईशानाय देवाय नमः ॐ पशुपतेर्देवाय नमः ॐ रुद्राय देवाय नमः ॐ रुद्राय देवाय नमः ॐ भीमाय देवाय नमः वरो देवाय नमः ॐ भवस्य देवस्य पत्न्यै नमः सर्वस्य देवस्य पत्न्यै नमः ॐ ईशानस्य देवस्य पत्न्यै नमः पशुपतेर्देवस्य पत्न्यै नमः ॐ रुद्रस्य देवस्य पत्न्यै नमः रुद्रस्य देवस्य पत्न्यै महादेवाय देवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईश्वरः सर्वभूतानां ब्रह्माधिपतिः ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदा शिवो सोमो वा एतस्य राज्यमाधत्ते यो राजा सन्राज्यो वासो मे नयजते देवसुवामेतानि हवीरुञ्च भवन्तु एतावन्तो मे देवानागुं सवाः तदेवास्मै सवान् प्रयच्छन्ति तयेनं पुनस्तु वन्दे राज्याय देवसु राजा भवति हर नमः पार्वतीपतये हर महादेव हर बोला शंकर भगवान की जय ॐ तत्पुरुषद्रुद्राय प्रचोदसे मे दृष्टमाय दव्यते ओ देवशन्तमयं हृदे सर्वाह्येष तस्मै रुद्राय निर्ममाय सलिलानि रक्षत्येकपदे त्रिपदे साधुष्पदे अष्टावदे नववदे बभूषे सहस्राक्षरापरमेन्दोमन् दिव्य सुवर्ण मंत्र पुष्पाक्षरान् नक्षत्रे नमस्कारान् समर्पयामि ईशानः सर्व विद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो हर नमः पार्वतीपतये हर हर महादेव శ్రీశైల కొండలు రావాలమ్మా చేతులు పైకెత్తాలి జయ బలో శ్రీశైల మల్లికార్జున భగవానికి స్ఫటికలింగేశ్వర భగవానికి జయ బలో కాశీ విశ్వనాథ భగవానికి